జై శ్రీ గణేష్ జై శ్రీ గురుదేవ జై శ్రీరామ్ మన హిందూ బంధువుల అందరికీ సహస్ర ప్రణాములు సమర్పణ వస్తుంది మీకు ఈరోజు అష్టకములలో శ్రీకృష్ణ అష్టకం శ్రీ మహాలక్ష్మి అష్టకం శివాష్టకం అట్లా ఎన్నో విధమైన అష్టకములు ఉన్నాయి దానిలో శివ పరమాత్మ చెందిన అష్టకమును మీ ముందు ఉంచుతాను అనగా శివాష్టకం శివాష్టకము భక్తి శ్రద్ధలతో బాగా పఠించిన సో శివ పరమాత్మ అనుగ్రహం సంపూర్ణముగా కలుగును శివాష్టకం ప్రభుం ప్రాణనాదం యువశ్వదం జగన్నాదనాదం సదానంద प्रभुं प्राणनादं विभुं ईश्वनादं जगन्नाथनादं सदानन्दवाजं भवद्भव्यभूतेश्वरं भूतनादं शिवं शङ्करं चम्भुमेशानमीडे भवद्भव्यभूतेश्वरं भूतनादं शिवं शङ्करं चम्भुमेशानमीडे गलेरुन्धमालं तनौ सत्पजालं महाकालकालं गणेशाधिपालं गलेरुन्धमालं तनौ सत्पजालं महाकालकालं गणेशाधिपालं जटाजूटगङ्गोत्परं गैर्विविशालं शिवं शङ्करं शम्भुमेशानमे जटाजूटगङ्गोत्तरं गैर्विशालं शिवं शङ्करं शम्भुमीषालमीरे मुदामाकरं मण्डनं मण्डयन्तं महामण्डलं भष्मभूषाधरन्तं मुदामाकरं मण्डनं मण्डयन्तं महामण्डलं भष्मभूषाधरन्तं अनारिन् अव्यपारं महामोहमारं शिवं शङ्करं शम्भुमेशानमिरे अनारिन् अव्यपारं महामोहमारं शिवं शङ्करं शम्भुमेशानमिरे वटादोनिवासं महा अट्टहासं महापापनासं सदा सुप्रकाशम् वटादोनिवासं महा अट्टहासं महापापनासं सदासुप्रकाशं उमेशं गिरीशं महेशं शिवं शङ्करं शम्भुमिशानमीरे उमेशं गणेशं गिरीशं महेशं शिवं शङ्करं शम्भुमिशानमीरे गिरित गिरीन्द्रात्मजं गृहिता ददेहं गिरौ संस्थितं सर्वदा पन्नदेहं गिरीन्द्रात्मजं गृहिताददेहं गिरौ संस्थितं सर्वदा पन्नदेहं परब्रह्मब्रह्मादिभिर्वान्दमानं शिवं शङ्खरं शम्भुमेशानमीदे परब्रह्म परब्रह्मब्रह्मादिभिर्वान्दमानं शिवं शङ्करं शम्भुमीशानमीरे कपालं त्रिशूलं खराभ्यं दधानं पदाम्बोजनंय कामं दधानं कपालं त्रिशूलं खराभ्यं ददानं पदाम्बोजनंय कामं ददानं बलिबद्धयानं सुराणं प्रदानं शिवं शङ्करं शम्भुमेशानमीडे बलिबद्धयानं सुराणं प्रदानं शिवं शङ्करं शम्भुमेशानमीडे शरच्चन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्यमित्रम् चरच्चन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्य मित्रम् अपन्नकलत्रं सदा चरितं शिवं शङ्करं शम्भुमेशानमीरे अपन्नकलत्रं सदा चरितं शिवं शङ्करं शम्भुमेशानमीरे हारं सर्पहारं सीताभूहा भूविहारं भवं वेदसारं निर्विकारं हारं सर्प हारं सीता भुविहारं भवं वेदसारं सदा निर्विकारं श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमीशानमीरे श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमीशानमीरे स्वयं यः प्रभाते नरस्मूलपानेह स्वयं यः प्रभाते नरस्मूलपानेह नरसमूलपाणेह पठेत्स्तोत्ररत्नं तिह्यपाप्य रत्नं पठेत्स्तोत्ररत्नं द्विहपाप्यरत्नम् सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रं समासाध्यमोक्षप्रयाति सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रं समासाध्यमोक्षप्रयाति सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रं समासाध्य मोक्षप्रयाति शिवाष्टकमनं भक्तिश्रद्धल బాగా పఠించిన సు శివానుగ్రహము కలుగుతుంది ఈ శివాష్టకంలోని ప్రతి పదము శివయ్య శ్రద్ధగా పరిశీలించి పఠించిన సు శివ పరమాత్మ అనుగ్రహం కలుగును ఇక్కడ ఈ విధంగా నేను చెప్పుడుకు కారణం మన హిందువులంతా పురాణములు భగవద్గీత భాగుతాము పఠించాలని